सुखायै सततं नमः कल्याणै प्रदां वृद्ध्यै सिद्ध्यै कुरु नमो नमः नैऋत्यै भूभृतां लक्ष्मी शरवाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणां प्रतिष्ठात्रे भूतानां चाखिलेशिरा भूतेषु सन्ततस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण याग्रस्तमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नश्वरेश्वरी शुभानि भद्राण्यविहन्तु चापदा या तां रं चोद्धतैत्यतापितै रस्माभिरीक्षा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिवाचो एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमव्याय उतो ये जाह्नव्या नृपनन्दन सा प्रवीत्तान् सुरान् सुरुर्भवद्भिः स्तूयते तृका शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रम् ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्रस्या पार्वत्या निःसृताम्बिका
कौशिकी समस्तेषु ततो लोकेषु गीयते तस्यान्तर्गतायाम् तु कृष्णा भूतापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम् परम् रूपम् बिभ्राणाम् सुमनोहरम् ददर्शदण्डो मुण्डश्च भृत्यौ शुम्भनुशुम्भयोः ताभ्याम् शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराजो भासयन्ति हिमाचलम् नैव तादृक्वचिद्रूपम् दृष्टम् केनचिदुत्तमम् ज्ञायताम् काप्यसौ देवी क्रियताम् च सुरेश्वरम् श्रीरत्नमति चार्वङ्गी द्योतयन्ती शस्त्रशा सा तु तिष्ठन्द्रौ ताम् भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोके तु समस्तानि साम्प्रतम् भान्ति ते गृहे ऐरावतः समानीतो गजरत्नम् पुरन्दरात् आदिजाततरुश्चायम् तथैवोच्चैश्वाहया विमानम् हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतम् यदासीद्वेदसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्कीनिम् ददौ चाद्यर्माला मम्लान पङ्कजाम् छत्रम् ते वारुणम् गेः काञ्चनस्रावि तिष्ठति तथायम् चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशोकयानिता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्दिजाताश्च समस्ता रत्नजातया वह्निरमितौ तुभ्यो अग्निशौचे च वाससि एवम् दैत्येन्द्ररत्नानि समस्तान्यारितानि ते श्रीरत्नमनिषा कल्याणि त्वया कस्मान्न गृह्यते ऋषिर्वाचो निशम्येति वचः शुम्भः सदा चण्डमुण्डयोः प्रेषयामासु सुग्रीवम् भूतम् देव्यामासुरम् इति चेति वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति संप्रीत्या तथा काव्यम् त्वया लघु सतत्र गत्वा यत्रास्ते शयो द्वेषेति शोभने सा देवी ताम् ततः प्राह लक्ष्णम् मधुरया गृहा भूत उवाचो देवीरैतेश्वर शुम्भस्तैलोक्ये परमेश्वरः दूतोऽहम् प्रेषितस्तेन तत्सकाशम्याग्रहा अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यादि सयाशृणुश्रुततो मम तैलोक्यमखिलम् मम देवावशानुगाः यद्यपागानम् सर्वानुराश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्निशेषता तथैव गजरत्नम् च रत्ना देवेन्द्रवाहनम् क्षीरोदमतनोद्भूतमश्वरत्नमापरैः उच्चैश्रवसंसौम्यम् दर्पणिमत्य समर्पितम् यानि यान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूताम् त्वाम् देवी लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् माम् वाम् मामियम् वापि निशुम्भमुरुविक्रमम् भजत्वम् चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलम् प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहताम् व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायेदम् राजते जगतो देव्युवाच सत्यमुक्तम् त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् तैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किम् त्वत्र यत्प्रतिज्ञातम् मिथ्या तत्क्रियते कथम् श्रूयामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो माम् जयति सङ्ग्रामे यो मे दर्पम् व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदागच्छतु शुम्भोऽत्र न शुम्भो वा महासुरः माम् जित्वा किञ्चिदेनात्र पाणिम् गृह्णातु मे लघु भूत उवाच अवलिप्तासि मह्यम् त्वम् देवि ब्रूहिमाकृता त्रैलोक्ये कः पुमाम् सृष्टे तग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानाम् सर्वे देवान वैयुधि तिष्ठन्ति सम्मुखे देवी किम् पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्तुर्येषाम् न संयुगे शुम्भादीनाम् कथम् तेषाम् श्रीप्रयासति सम्मुखम् सा त्वम् गच्छ मयिवोक्ता पार्श्वम् शुम्भनुशुम्भयोः केशाकर्षणनिर्धूतो गौरवामागमिष्यसि देव्यो एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किम् करोमि प्रतिज्ञामे यदनादोषिता पुरा सर्वम् गच्छ मयोक्तम् ते यदेतत्सर्वमारतः
तदा चक्ष्वासुरेन्द्रायो सत्ययुक्तम् करोतु गतो जगदम्बार्पणमस्तु। नमश्चण्डिकायै ॐ ऋषिर्वाच इत्याकर्णवचो देव्या सौदूतो महर्षपूरितः समाजश्च समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्योमाकर्ण्यासुरराट्टतः सक्रोधप्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशुत्वम् स्वसैन्यपरिवारितः कामानयपदादृष्टाम् एषाकर्षणविफला तत्प्राग्रान्तश्चिद्यदिवोत्तिष्ठते परः सह वर्तव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिर्वाचो एतान्यप्तसतः शीघ्रम् स दैत्यो धूम्रलोचना मृतश्रष्ट्या सहस्राणाम् असुराणाम् धृतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तुहिना च न संस्थिताम् जगालोचेत्रयायीति मूलम् शुम्भनुशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्मयामेश केशाकर्षणविह्वला देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृता बलान्नयसिमामेवम् ततः किम् ते करोम्यहम् ऋषिर्वाच इत्युक्तः स्वप्यधावत्तामसुरो धूम्रलोचना हुङ्कारेणैव तम् भस्म सा चकाराम्बिका तथा अथ क्रुद्धम् महासैन्यमसुराणाम् तदाम्बिका भवरक्षसायकैस्तीक्ष्णैः तथा शक्तिपरश्वधैः कोपात्मात्वा नादम् सुबहिरवम् पपातासुरसेनायाम् सिंहो देव्या सुवाहना कांशित्करप्रहारेण दैत्यानास्येन चापुरान् आक्राम्यचारेणान्यान् सुजानमासुरान् केषाञ्चित् प्राणयामासो नखैः कोष्ठानि केशरि तथा तत्प्रहारेण शिरांसि कृतवान् कृतव विच्छिन्नबाहुशिरसः कृतास्तेन तदापरे पपौ चतुरम् कोष्ठादन्येषाम् धृतकेसरः क्षणेन तद्वदम् सर्वम् स्वयम् नीतम् महात्मना तेन केशरिणा देव्या वाहनेनातिगोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् चोक्षयतम् कृष्णम् देवी केसरिणातरा चुकोपदैत्याधिपति शुम्भप्रस्फुरिताधरा आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्भौभिः परिवादितौ तत्र गच्छत गत्वा च सा समानीयताम् लघु केशेष्वाकृष्यबद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यामहतायाम् दुष्टायाम् सिंहे च विनिपादिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामताम्बिकाम् जगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच आज्ञत्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गवलोकेतायुरभ्युतदायुधाः दर्शुस्ते ततो देवीमीषद्धासाम् व्यवस्थिताम् सिंहस्योपरिशैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा ताम् समादातु मुद्यमम् चक्रुरुद्गताः आकृष्ट चापासिधरा तथा नेतत्समीपकाः ततः कोपम् चकारोच्चैरम्बिका तानरीम् प्रति कोपेन चास्यावदनम् मसीवर्णमभूत्तदा विपुणीकुटिला तस्या ललाटपलकान्द्रुतम् कालीकरालवदना विनिष्क्रान्तातिपाशिनि विचित्रघणवाङ्गधा नरमाला विभूषणा वीविचर्मपरीधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्नारक्तनयना नादा पूरितदेहमुखा सा वेगेनायुपदा घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामुपक्षेत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राही योधघण्टा समन्वितान् समादायैव हसेन मुखे चिक्षेपवारणान् रथैव योधम् दुरगैरथम् सारथिना सह निक्षिप्यवक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकम् जग्राहकेशेषु ग्रीवायामथ चापरम् पादेनाक्रम चैवान्यमुरुसान्योपबोधयत तैर्मुक्तानि च शस्त्राणि महास्त्राणि तासुरैः मुखेन चक्राहर्षा दशनैर्मथितान्यपि बलिनाङ्गतबलम् सर्वमसुराणाम् दुरात्मनाम् ममर्ता भक्षयश्चान्यान्यांश्च ताडयत्तथा असिनान्येता केचित् केचित् खड्वाङ्गताडिताः जमुर्विनाशमसुरा दन्ताग्रापि हतास्तथा क्षणेन तद्बलम् सर्वमसुराणाम् निपातितम् दृष्ट्वा चण्डोऽपि दुद्रावो ताम् कालीमतिभीषणाम् शर्ववर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरा चाधयामाश्चक्रैश्च मुण्डक्षिप्रैः सहस्र कानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभूर्यथार्गबिम्बानि सुबहूनि गनोदरम्
ततो जहासाधिरुषा भीमम् भैरवनादिनि कालीकरालवक्रान्तदुर्दशदशनोज्ज्वला पृथाय च महासिंहम् देवी चण्डमदावतो गृहीत्वा जासकेशेषु शिरस्तेनासिनाच्छिनतो अथ मुण्डोऽप्यदावृत्ताम् दृष्ट्वा चण्डम् निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतम् वृषा हतशेषम् ततस्सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डमहावीर्यम् दिशो भेदे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च काः प्रचण्डार्थासौ मिश्रमभ्येत चण्डिकाम् मया कवातौ वरुतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयम् शुम्भम् निशुम्भम् च हनिष्यसि ऋषिर्वाच कालानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिका वचा यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डे ततो लोके ख्याता देवी भविष्यति जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिर्वाच चण्डे जने दैते मुण्डे च पिरातिरे बहुलेषु सैन्येषु क्षयितेषु सुरेश्वरः ततः कोपराधीन चेता शुम्भप्रतापवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेश अद्य च सर्वबलैर्दैत्याः षडशीतिलायाम्बूनाम् चतुरशीतिर्निर्यान्तो स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशत्सुराणाम् कुलानि वै शतम् कुलानि धौम्राणाम् निर्गच्छन्तु माद्या कालकादौरुता मौर्याः कालकेया सदासुराः युद्धाय सच्चान्द्रियान्तु आद्यया कृता मम इत्यान्याप्यासुरपतिः शुम्भो भैरवशासनः निर्जगामहासैन्य सहस्रैर्भोभिर्वृता आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् जास्वनेः पूरयामास धरणी गगनान्तरम् ततस्यम्भो महानादो मतीव कृतवान् नृप घण्टास्वनेन तन्नादो मम्बिका चोपबृंहयतो ननुजासिंहघण्टानाम् नादा पूरितदिमुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितान्ना तम् निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तता काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपो विनाशाय सुरक्षाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेशुको विष्णूनाम् महेन्द्रस्य च शक्त्र्यः शरीरेभ्यो विधिश्वरम्य तद्रूपैश्चण्डिकाम्ययौ यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेवैतच्छक्तिरसुराम्योद्धुमालयौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलौ कायाता ब्रह्मणः शक्तिर्ब्रह्माणि साविधीयते माहेश्वरी विषारूढा त्रिशूलवरधारिणी महायवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमव्यायौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थता शङ्खचक्रगदा शार्ङ्गो खड्गहस्ताभ्युपायौ यज्ञवाला मधुरम् रूपम् या बिभ्रतो हरेः शक्तिस्साप्यायौ तत्र वाराही बिभ्रति धनु नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशम् वपु प्राप्ता तत्र सदाक्षेपो क्षिप्तनक्षत्रसम्मति वज्रास्तादयैरी गजराशोपरिस्था प्राप्ता सहस्रनयना यथा शक्रस्तदैव सा ततः परिवृतस्तादीरीशानो देवशक्तिः अन्यथा मधुरा शीघ्रम् मम प्रीत्याः चण्डिकाम् ततो देवि शरीरात्तु विनिश्वान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनादिनि सारादुम्रजटिलीशानोमराजूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भन् शुम्भयोः रोहिशुम्भम् निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवा सत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभराम् देवाः सन्तु हविर्भ्या यूयम् प्रयातकालम् यदि जीवितुमिच्छत बलावदे पादत चेत् भवन्तो युद्धकाङ्क्षणः यतो नियुक्तोदौत्येन तया देव्या शिव स्वयम् शिवदूती लोकेऽस्मिन् सदस्साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः शर्वाख्यातम् महासुराः महर्षा पूरिता जग्मुर्यत्र कात्यायिनी स्था ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिर्षास्तान् देवी ममरार्यः सान्त्रैतान् बाणान् शुलशक्तिपरशुरान् चिच्छेदल्यात्मातो धनुर्मुक्तैर्महेषुभिः तस्या कृतस्तदा काली शूलपातविदारितान् खट्वाङ्गपोषितान् विशालीन् कुर्वन्ती व्यजरत्रा कमण्डलक्षेपो हरवीर्यानतौ यथा
कर्माणि जागरोत् शत्रून् येन येन स्मृतावती माहेश्वरी शुभ्रेण तथा चक्रेण वैष्णवी दैत्यालजघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रे पुरुषपात्रेण शतशो दैत्यदानवाः पेतुर्विदारता पृथ्व्यां मृगरोह प्रवर्षणा ृष्टवक्षतामूर्त्यान्यपदम् चक्रेण चकारितान्यान् भक्षयन्ति महासुरान् नारसिंहेचारालौ माता पूर्णदिगम्बरा चण्डाट्टाः सैरसुराः शिवदूत्यभिदूषिताः हेतु पृथिव्याम् पतितान् तान् च खादात सा तदा इति मात्रगणम् क्रुद्धम् वर्षयन्तम् महासुरान् विश्वाभिपायैर्विभैर्नेषुर्देवादिसैनिकाः परायन परान् दृष्ट्वा दैत्यान् मातृगणार्तान् योद्धुमभ्यायो कृतो रक्तबीजो महासुरा रक्तबिन्दुरिता भूमौ पतत्यस्य शरीरता समुत्पतति मे दिन्याम् तत्प्रमाणस्तदासुरा युजय सकलापाणि रङ्गशक्त्या महासुरा ततश्चेन्द्रियसुभद्रेण रक्तबीजमताडयतु पुरुषेणाः तस्याशु बहु शुश्रावशोणितम् समुत्तस्तुस्ततो योगाः सद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवा तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि योधस्तत्र पुरुषारक्तसम्भवाः समम् मार्गभिदत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा वाहरक्तम् पुरुषास्ततो जाता सहस्रा वैष्णवी समरे चैनम् चक्रेणाभिजगानो हृदयाकाळयामासो ऐन्द्रीतमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुद्रस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्याजगानकौमारी वाराही त्रिलासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स जागदयादित्यः सर्वा एवाहनपृथगो मातृः कोपसमाभीष्टो रक्तबीजो महासुरा तस्यार्थस्य बहुधा शक्तिशूलादिभिर्भुवि उपातो वै रक्तोभस्तेना सञ्चतसोऽसुराः तैश्चासुरासृसम्भूतैरसुरैश्च सलम् जगतो व्याप्तमासीत् ततो देवाभयभाजगमनुत्तमम् तान्षण्णान् सुरान् दृष्ट्वा चण्डिकाप्राहसत्वरा उवाचकालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मच्छस्रपात्सम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्षत्वम् वक्त्रेणानेन वेगिना रक्षयन्ती च रणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्यक्षीणरक्तो गमिष्यति रक्ष्यमाणास्तया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूरेणाभिजभानतम् मुखेन काले जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथो गदया तत्र चण्डिकान् न चास्या वेदनाम् चक्रे गदा पातोऽर्पिकामपि तस्याः तस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्रिता यस्य रक्तपातान् महासुराः तां चकादात् चामुण्डा बभौ तस्य च शोणितम् देवी शूलेन वज्रेण प्राणैरसिभिरेष्टिभिः जघानरक्तगीयम् तम् चामुण्डामीतशोणितम् स्वपालकमयि पृष्ठे शस्त्रसङ्गसमाहतः नीरक्तश्च मयि काल रक्तबीजो महासुरा ततस्ते हर्षमकुलमुवापुस्तृशान्को तेषाम् मातृगणो जातो ननर्तासिन्मदोर्धतः जगदम्बार्पणमस्तु। विजितमिदमाख्यातम् भगवन् भवतामुव देव्याश्चर्माहाद्यम् रक्तबीजवदाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपादिते त्रिकालशुम्भो यत्कर्म शुम्भस्यातिकोपनः ऋषिर्वाच त्रिकालकोपमधुरम् रक्तबीजे निपादिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमधुवान् अभ्यावन्निशुम्भोत मुख्यासुरसेनया तस्याकृतस्तदा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौ पराकृता हन्तुम् देवीमुपायौ
राजकाम् महावीर्य शुम्भोऽपि सुबलैर्कृता नियन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोगरम् मेघयोरिव वर्षतोः चिच्छेदास्ताम् शरास्ताभ्याम् चण्डिका सुशरोत्करैः तारयामास्ताङ्गेषु शस्त्रौ वैरसुरेश्वरौ निशुम्भो निशतम् षड्गम् चर्म चादाय सुप्रभम् अताडयन्मूर्निसिंहम् देव्या वाहनमुत्तमम् ताडिदेवाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याश्चिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेप सोऽसुरा रामप्यसिद्धाचक्रे चक्रेणाभिमुखा गताम् गोपाल्मापो निशुम्भोत शूलम् जग्राहदानवा आयानन्दम् पुष्पवातेन देवी तच्चापि चूर्णयो आविद्याजगताम् सोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या च शूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् नमायान्तम् दैत्यपुङ्गवम् आहत्य देवि बाणौ वैरपातयत भूतले तस्मिन्निपतते भूमौ निशुम्भे भीम विक्रमे रातर्यतीव संक्रुद्ध प्रयोहन्तुमम्बिकाम् स्वरथसरथात्युच्चैर्गृहीत परमायुधैरैरष्टाभिरुदैर्व्याप्याशेषम् बभौ नभा तमायान्तम् समालोक्य देवी शङ्खमवादयतो याशतम् चापि धनुषश्चकारातीव दुःसहम् पूरयामास कुबोधय मण्डलासुरेण च समसदैतसैन्यानाम् तेजो वधविधायिना तदस्मिंहो महानादैस्त्याशितेव महामदैः पूरयामास गगनम् तथैव निशोदशो तत्काले समुत्पत्य गगनम् क्षमामताडयतो तदाभ्याम् तन्निनादेन प्राक्सुनास्तेति रोहिताः अट्टाट्टः समशिवम् शिवदूती चकार तैश्शब्दैव सुरास्तेषु शुम्भः कोपम् परम् ययौ दुरात्मनिष्ठश्चेदैर्याजारम्बिका यदा तदाजयत्यभेदम् देवैराकाश संस्थितैः शुम्भेणागत्या शक्तिर्मुक्ता ज्वालादिभीषणा आयान्तिमतिकूटा वा सा निरस्ता महोर्गया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिस्वनोरो जितवानवनीपते शुम्भमुक्तान्शरान् देवी शुम्भतत्रैकान्शरान् चिच्छेद सुचरैरुदरैः शतशोतसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिषकानुतम् स्वदाव्यतो भूमौ मूर्तितो निपपातः ततो शुम्भसम्प्राप्य चेतनामात्तकार्मुका आचकानशरैर्देवी कालीम् केशरणम् तथा पुनश्च कृत्वा बाहूनामयुतम् धनुजेश्वरा चक्रायुधैर्दितश्चादयामास चण्डिकाम् ततो भगवती कृत्वा दुर्गा दुर्गाभिनाशिनी चिच्छेदतानि चक्राणि सुशरैकायकाम् तथा ततो निशुम्भो वेगेन गदा मादाय चण्डिकाम् अभ्यदावत वै हन्तुम् दैत्यसेना समावृता तस्यापतदैवाशु गदाम् चिच्छेद चण्डिका खड्गेण शुधारेण सदशूलम् समाददे शूलास्तम् समायान्तम् निशुम्भमुरारदनम् विद्यविद्यादिशूलेन वेगाविद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्यस्तोपरः महाबलो महावीर्य सृष्टेति पुरुषो वदन् तस्य निष्कामको देवी प्रहस्य सुमवर्त्रः शिरश्चिच्छेद खड्गेन ततो सा उपदद्भुवि ततः सिंहशरादोकरम् तंष्टाक्षुण्णशिरोधरान् असुरान्ताम् तदा काली शिवदूती तदा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेशुर्महासुराः ब्रह्माणि मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरीशूलेन भिन्ना वेतुसदा परे वाराहीतुण्डगातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रियसदाग्रौ मूक्तेन तथा परे केचित् विनेश्वरसा केचिन्नष्टामाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच निशुम्भम् नेतम् दृष्ट्वा भ्रातरम् प्राणसंहितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो प्रवीर्यः बलाबले पादृष्टे त्वम् मा दुर्गे गर्वमाव अन्यासाम् बलमाश्रित्य युद्धते यातिमानिनि देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा पश्यशृङ्गादुष्मयेव विशन्त्यो मध्यभूतया ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यासनुगमूरेकैवासीत् तथाम्बिका देव्युवाच अहम् विभूत्या बहुवीर्यरूपैर्यदा तदा तत्समृतम् नैकैव तिष्ठाम्यायौ स्थिरो भव
निषुर्वाच ततः प्रवृते युद्धम् देव्या शुम्भस्य चोभयोः पश्याम् सर्वदेवानाम् असुराणाम् च दारुणम् शरवर्षैश्चैश्चैव दारुणैः तयो युद्धमभूय सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुचेयान्याम्बिका प्रपञ्चतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन च अस्त्राणि दिव्यानि परमेश्वरि प्रपञ्चलीलेयोगो हुङ्कारोच्चारणादिभिः ततश्चर्षतैर्देवी माच्छादयतसोऽसुरा सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभि छिन्ने धनुष दैत्येन्द्रस्तथा शक्तिमधारते चिच्छेद देवि चक्रेण तामप्यस्य करे स्वाम् ततः खड्गमुपादायो शतचन्द्रम् च भानुरो अद्भुतापतदा देवीम् दैत्यानामधिवेशरा तस्यापतदैवाशु खड्गम् चिच्छेद चण्डिका धनुर्मुक्तैश्चैर्वाणैश्चरणचार्गपरामलम् अदाश्वसदा दैत्यश्चिन्नधन्वापि सारथि चक्रामुद्गरम् घोरमम्बिकानधनौ तथा चिच्छेदापतदस्तस्य मुद्गरम् निषदैश्वरैः तथापि सोऽप्यधावत्ता मुषिमुद्गम्य वेगवान् समुष्णिवार्यामास हृदये दैत्यपुङ्गवा देव्या सञ्जापि सा देवी बले नो रसताडयो न प्रहाराभ्यतो निपपातमहि बले दैत्यराजसहसा पुनरेव होत्तता उत्पत्त्य च प्रवीर्योच्चैर्देवीम् गगनमासिता तत्रापि सा निराधारा यूलेतेन चण्डिका नियुद्धम् खेददा दैत्यश्चण्डिका चोदरस्परम् चक्रतु प्रथमम् सिद्धौ मुनिविस्मयकारकम् ततो नियुद्धम् सुचरम् कृत्वा तेनाम्बिकासो उत्पात्य प्रहार्यामासो चिक्षेपधरणीतले सक्षिप्तो वधरणीम् प्राप्य मुष्टिमुद्यमवेगा अभ्यदावत दुष्टात्मा चण्डिकाघनेशयामायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पादयामासो कृत्वा शूलेन वक्षसि सर्वरासुपपातोर्व्याम् देवी शूलाकर्षथा चालयन् सकलाम् कृतिम् सापिद्वीपाम् स पर्वताम् ततः प्रसन्नमये तस्मिन्द्राग्मणि जगत्स्वास्थ्यमतीवापो निर्मलम् चापवन्द्वा उत्पादमेघासोऽल्काये प्रागासंश्लेषमम्बयुः सहतो मार्गवाहिन्यस्तथा संसत्रपादते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः प्रभोर्णेते तस्मिन् गन्धर्वाकृतम् यौ अवादयन् सदैवान्येन दुष्टाक्षरोगणाः वो पुण्या सदा वाता सुप्रभो भूतिवाकरा जज्जदुश्चाग्नेः शान्ता शान्ताजनितसुनाः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच देव्या हले तत्र महासुरेन्द्रे सेन्द्रासुरावन्निपुरोगमास्ताम् कात्यायनीम् दुष्टवरिष्ठलाभाविकाशभक्ताब्ज विकाशिताशाः देवी प्रपन्नार्ति हरे प्रसीद प्रसीदि मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देविचराचरस्य आधारभूता जगतः स्वमेका महि स्वरूपेण यतः स्थितासि अपामस्वरूपस्थितया त्वयैदोप्याये कृष्णमलङ्ग्यवीर्ये त्वम् वैष्णवी शक्तिरनन्दवीर्या विश्वस्य बीजम् परमासि माया सम्मोहितम् देवि समस्तमेतत्त्वम् वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्तास्तव देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम् वयैतत्काले स्तुतिस्तव्यपरा परोक्ति सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वम् सुता सूर्यदेवा भवन्तु परमोक्त्या सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणि नमोऽस्तुते काष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपगतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानाम् शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्थ परित्राणपरायणे सर्वस्यापि हरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्ते ब्रह्माणि रूपधारिणि कौशाम् रक्षतिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्रायुधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटभृते महाशक्तिधरे नगे कौमारीरूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाचार्यीरपरमायुधे प्रसीदवैष्णवी रूपे नारायणि नमोऽस्तुते ग्रीवोग्रमहाचक्रे दंशो धृतवसुन्दरे वरारूपिणि शिवे नारायणि नमोऽस्तुते सिंहरूपेण हन्तुम् दैत्यान्तकोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते क्रीडिति महावज्रे सहस्रनयनोऽस्तुते
मित्रप्राणहरे चैन्द्री नारायणि नमोऽस्तुते शिवदूतीश्वरूपेण हतवैद्य महाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डवदने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वतीवरे भूतिवा प्रभृतांसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयव्यस्तायिनो देवि दुर्गे देवि नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातुनस्रवभीतिभ्यकात्यायिनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनस्तदैत्यतेजांसि सुनेना पूर्या जगत् सा घण्टा पातु नो देवी पापेभ्यो न सुतानिव असुरास्ते तुसा पङ्को चर्चितस्ते करो चुला शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् लोकान्शेषानपां त्रिपृष्टा रुष्टा तु कामान् सकला नवीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति एतत् कृतं यत् कथनं त्याज्य धर्मद्विषां देवि महासुराणाम् रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्याषु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या ममत्वकर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम्